इपिजि पाठशालायां भवतां समेषाम् अन्तेवासिनां स्वागतम्। अहमस्मि जयकांत शर्मा, श्रीलाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरण विभागे आचार्यपदे अध्यापयन्। अद्य भवतां समेषां कृते पाणिनीय व्याकरणस्य अष्टाध्यायी नामकस्य ग्रन्थस्य विषये परस्परम् आलापं करिष्यामः। पाणिनी अष्टाध्याय्याः स्वरूपं किं, व्याकरणशास्त्रस्य का परम्परा, तत्परम्परायाम् अष्टाध्याय्याः किं स्वरूपं, कथं ग्रन्थोऽयं व्याकरणशास्त्रस्य प्रातिनिध्यं कुरुते। तत्र इदम् अवश्यम् अवधेयं यत् मानवजीवने ईश्वरेण प्रदत्तम् एकम् उपायनं विद्यते, वाक् वाणी, याम् आश्रित्येव मानवस्य सर्वेऽपि व्यवहाराः, सर्वाः अपि प्रवृत्तयः चलन्ति। अतो हेतोः युक्तम् आह दण्डी, इदम् अन्धं तमः कृत्स्नं जायेत भुवनत्रयं, यदि शब्दाहोऽयं ज्योतिरासंसारं न दीप्यते। अस्माभिः प्रयुज्यमाना भाषा संस्कृता स्यात्। अतो हेतोः संस्कृतया भाषया भवितव्यम् इति धिया, व्याकरणसंस्कारं विना सा भाषा संस्कृता अन्वर्थतः भवितुं नार्हति। अतो हेतोः युक्तम् आह आदिकविः भगवान् वाल्मीकिः, संस्कारेण यथा हीनां वाचमर्थान्तरं गतां, वाक् तदा अर्थान्तरं गच्छति यदा संस्कारेण हीना भवति। अतो हेतोः शब्दसाधुत्वाय अस्य शब्दस्य कः अर्थः, कस्मिन् अर्थे अस्य प्रवृत्तिनिमित्तम् इत्यादिकं सर्वं विज्ञातुम् अधिगन्तुं व्याकरणशास्त्रम् अस्माभिः अध्येतव्यम्। तद्दिशि इदम् अवश्यम् आकलनीयं यद् यावत् व्याकरणज्ञानं नास्ति तावत् तथा अन्धस्य हस्तावमर्षः भवति, तथैव वाक्यविषयिणी शब्दविषयिणी संशीतिः सर्वदा अस्माकं हृदये तिष्ठति। तस्याः संशीतेः अपनयनाय व्याकरणं ज्ञानं तत्रापि वर्तते। बहुविधं व्याकरणं, तत्र पाणिनीयव्याकरणं सर्वातिशायि वर्तते। पाणिनीयव्याकरणविषये अनन्तरं वयं विचारं करिष्यामः। महाव्याकरणेन भर्तृहरिणा युक्तमेव उक्तं यत् अर्थप्रवृत्तितत्त्वानां शब्दाः एव निबन्धनं, तत्त्वावबोधशब्दानां नास्ति व्याकरणाद्रिते। व्याकरणस्य किं लक्षणम् आदौ अस्माभिः विचारणीयम्। व्याक्रियन्ते व्युत्पाद्यन्ते शब्दाः अनेन इति व्याकरणम्। अपशब्देभ्यः शब्दान् पृथक् कृत्य येन साधनेन शब्दाः व्युत्पाद्यन्ते, येन हेतुना येन उपकरणेन शब्दाः व्युत्पाद्यन्ते, तद् व्याकरणं भवति। तादृशव्याकरणस्य अतितरां प्राचीनत्वम् अस्याः परम्परायाः विद्यते। अतः यजुर्वेदेपि वि उपसर्गपूर्वक्रीधातोः बहुधा अस्मिन्नेव अर्थे प्रयोगः दृश्यते, यथा नामरूपे व्याकरवाणी, दृष्ट्वा रूपे व्याकरोत् इत्यादीनां वचनानां तत्र तत्र वेदेषु उपलब्धेः व्याकरणार्थस्य अनादित्वं वेदवत् वर्तते। एवमेव गोपथब्राह्मणे अपि ओङ्कारं पृच्छामः, कः धातुः, किं प्रातिपदिकं, किम् आख्यातम् इत्यादि वाक्यानां तत्र उपलम्भात् व्याकरणपरम्परायाः व्याकरणार्थस्य अनादित्वम् अतितरां प्राचीनत्वम् एव प्रमाणितं भवति। न केवलम् इत्येतावदेव, अपि तु आदिकविः भगवान् वाल्मीकिः भगवतः हनुमतः महावैयाकरणत्वं प्रमाणयन् आह नूनं व्याकरणं कृत्स्नम् अनेन बहुधा श्रुतं, बहुव्याहरतानेन न किञ्चिदपभाषितं। तत्रैव वाल्मीकिरामायणे सोऽयं नवव्याकरणार्थवित्ता ब्रह्मा भविष्यत्यपि ते प्रसादात् इति उल्लिख्य हनुमतः नवसु व्याकरणेषु प्रावीण्यं तेन निर्दिष्टम्। इत्येतावतापि तद् ज्ञातं भवति यत् न केवलं व्याकरणशास्त्रम् अतितरां प्राचीनं। ऋक्तन्त्रव्याकरणेपि दृश्यते यत् व्याकरणशास्त्रस्य आदिमः प्रवक्ता कः, कथम् आदिमेन प्रवक्त्रा व्याकरणपरम्परायाः
क्रमः कथम् आरब्धः तस्य सङ्केतः तत्र प्राप्यते। तद्यथा ब्रह्मा बृहस्पतये प्रोवाच, बृहस्पतिः इन्द्राय, इन्द्रो भरद्वाजाय, भरद्वाज ऋषिभ्यः, ऋषियो ब्राह्मणेभ्यः, एवं क्रमेण व्याकरणस्य लोके प्रचारः प्रसारः अभूत्। यथा सर्वासां विद्यानाम् आदिप्रवक्ता ब्रह्मा मन्यते, तथैव व्याकरणस्यापि प्रवक्ता ब्रह्मा एव भवतु, नास्ति विप्रतिपत्तिः। एवं पाणिनीव्याकरणेपि दशानां वैयाकरणानां तत्र तत्र सूत्रकारेण समुल्लेखः कृतः, किञ्च सूत्रान्तरेपि आङ्चापः औङ् आपः इत्यनयोः सूत्रयोः औङ् आङ् इति किं, तत्र टीकाकृद्भिः एतद् व्याख्यानं कृतं यत् एतत् सर्वमपि प्राचां वैयाकरणानां संज्ञा। इत्यनेन विज्ञापितं भवति यत् पाणिनेः पाणिनिरपि पूर्वेषां वैयाकरणानां संज्ञादिकं स्वीचकार, पाणिनिना ताः संज्ञाः तत्र तत्र प्रयुज्यमानाः सुकृताः पाणिनिना। इत्थं वैयाकरणानां व्याकरणशास्त्रस्य च काचित् प्राचीना परम्परा, सदातनी परम्परा, पुरातनी परम्परा वर्तते इति सूत्रामेव ज्ञातं भवति। श्रूयते परम्परायां बहूनि व्याकरणानि अभूवन्, तत्र यत् ऐन्द्रं, चान्द्रं, कासकृष्णम्, आपिशलं, शाकटायनं, सारस्वतं, पाणिनीयं, नवानां वैयाकरणानां तत्र तत्र समुल्लेखः प्राप्यते। एतेनापि व्याकरणस्य काचित् प्रशस्ता परम्परा वर्तते। तत्र तेषु सर्वेष्वपि व्याकरणेषु पाणिनीयं यद्व्याकरणं तस्य सर्वातिशायि महत्त्वम्। अस्य व्याकरणस्य आविष्कर्ता भगवान् पाणिनिः। लोके प्रतिभावतां महापुरुषाणां नामोल्लेखप्रसङ्गे नूनं पाणिनेः नाम आयास्यति। अपूर्वं किमपि व्याकरणं व्यरीरचत्, तस्य व्याकरणे किं वैशिष्ट्यम्, एतत् आविष्कारस्तु अनन्तरं भविष्यति। परन्तु पाणिनिविषये यथा अयं प्रतिभाशाली महात्मा, तपस्वाध्याय निरतः महात्मा व्याकरणं व्यरीरचत्, तद्विषये तावदेव तमः वर्तते तद्देशकालम् आश्रित्य, तज्जन्मकालम् आश्रित्य कस्मिन् देशे स भगवान् जन्म स्वीचकार, कञ्च देशं स अलञ्चकार, कदा तस्य जन्म अभूत् इत्यादिकं सर्वं तमसा व्रतमेव विद्यते। अथापि पाणिनिः इति नाम्ना विज्ञातं भवति यत् पाणिनस्य कस्यचित् ऋषेः स अपत्यं स्यात्, पाणिनस्य अपत्यं पुमान् पाणिनिः इति अभिधानेन ज्ञातं भवति। नूनं नाम किञ्चित् अन्यदेव स्यात्, परन्तु पाणिनिः इति नाम्ना तद्धितान्तेन इत्थं ज्ञातं भवति यत् इदं नाम स्वाभाविकं नास्ति। तत्र पाणिनिविषये इदमपि उच्यते यत् अयं दाक्षीपुत्रः वर्तते, किञ्च शालातुरीयः वर्तते। तु शालातुरीयसंज्ञया तस्य स कस्य देशस्य वास्तव्यः, कं देशं जजनुषा आचरणेन, अध्यापनेन, स्ववृत्त्या, अलञ्चकार इत्यादिकं ज्ञातं भवति। किञ्च तस्य मातुः नाम दाक्षी, पितुश्च नाम पाणिन इति नामकः कश्चित् ऋषिः, पाणिनिः इति अतितरां वैशिष्ट्यपूर्णं विद्यते इत्यत्र न कस्यापि संशीतिः। भगवान् पाणिनिः प्रदीप्तप्रतिभावतां महापुरुषाणां मध्ये कश्चित् अन्यतमः महाप्रभावो महर्षिः, यस्य अनन्यसाधारणशैमुषीं विचिन्त्य अर्वाचीनः अपि पाश्चात्याः विद्वांसः अत्यन्तं चमत्कृताः सन्ति। यस्य अष्टाध्यायी मानवीयमेधायाः निकषाय माना वर्तते, यथा अस्य महापुरुषस्य पण्डितप्रकाण्डस्य महर्षेः प्रभावः वर्तते, तथैव अस्य जीवनकालः, जन्मस्थानम् इत्यादिविषये सर्वमपि वस्तुजातं तमशाव्रतं विद्यते। केनापि ऐतिह्यविदा न निश्चित्य इत्थम् अभाणि यत् अस्य महर्षेः जन्मभूमिः इयं,
अयं च तस्य जन्मकालः इति किमपि स्पष्टतया केनापि नोक्तम्। परन्तु वर्तते कालविदां शृङ्खला यत्र यथा अर्वाचीनाः केचन कीथप्रभृतयः मैक्डोनल्ड् मैक्स् मूलर् प्रभृतयः सन्ति, ये हि कश्चित् कालः निर्धारितः पाणिनेः, तथापि ये अस्माकं यदिष्ठिमीमांसकमहामहोदयाः सन्ति तैरपि कश्चित् कालः निर्धारितः, यथा एकोनत्रिंशत् सहस्रं ख्रीष्टाब्दात् प्राक् तस्य कालः स्यात् इति अनेकाभिः उपपत्तिभिः साधितं पाणिनेः अयमेव कालः स्यात् इति। पाणिनेः विषये अयमपि श्लोकः प्रथते विद्वन्मण्डलीषु यत् कथङ्कारं भगवान् पाणिनिः स्वतपसा भगवन्तं महेश्वरं पर्यतोषयत्, तुष्टात् तस्मात् कथम् अक्षरसमाम्नायः तेन अधिगतः, इयम् अक्षरसमाम्नायम् आश्रित्य सम्पूर्णमपि व्याकरणं तेन प्रस्तुतं, येन अक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। पाणिनेः अनेकाः कृतयः सन्ति, तासु कृतिषु अष्टाध्यायी अतितरां महत्त्वपूर्णः। अष्टाध्यायी यथा नाम्नैव गम्यते अष्टसु अध्यायीषु विभक्ता इयम् अष्टाध्यायी, अतः अनेनैव नाम्ना अयं ग्रन्थः प्रोच्यते। मानवप्रतिभायाः उत्कृष्टरचनारूपेण अयं ग्रन्थः प्रथते विद्वत्समाजेषु। यद्यपि अन्यान्यपि व्याकरणानि सन्ति तर्हि सकलसामग्री सम्भृतत्वात् अयं ग्रन्थः सर्वातिशायी विद्यते अत्रैव ग्रन्थे, अत्रैव व्याकरणे। व्याकरणग्रन्थे लौकिकानां वैदिकानां सर्वविधानामपि पदानां व्याकरणं विद्यते, किञ्च प्रकृतिप्रत्ययविभागप्रदर्शनद्वारा शब्दानां कथमिव व्युत्पादनं कर्तव्यम् इति तत्र व्यवस्थापनम् अत्र विद्यते। दृश्यते पाणिनेः समक्षं तत्र यास्कादनन्तरं भाषायाः कृते किमपि तथा साधनं नासीत्, यतोहि तदानीम् अभिनवाः केचन शब्दाः भवन्ति स्म, तेषां व्यवस्थापनं पूर्ववर्तिना व्याकरणेन न कर्तुं शक्यते स्म। अतो हेतोः तच्चिन्तायां भगवान् पाणिनिः तादृशं व्याकरणं रचयामास यत्र भाषायाः सर्वविधं सर्वविधसमस्यायाः समाधानं तत्र पाणिनिव्याकरणे दृश्यते। अतः तद्वैशिष्ट्यमेव आलक्ष्य विद्वद्भिः समुद्घोषः कृतः। पाणिनीयरचनायां भाष्यकारस्य भगवतः पतञ्जलेः कियान् अभिसन्धिः इति अस्माभिः द्रष्टुं शक्यते, यत् सूत्रविन्यासे सूत्रस्य स्वरूपे वार्तिककारेण वार्तिकानि रचितानि, अथापि भाष्यकारस्तु पाणिनिन्यासे एव महतीं श्रद्धां दधाति। तद्यथा सुध्युपास्यः इति सिद्धिप्रसङ्गे सुधय उपास्यः इत्यवस्थायां यदा संयुगान्तस्य लोपः इति शास्त्रं पुरस्तात् आगतं भवति, तदानीं संयुगान्तस्य लोपे प्राप्ते तत्र वार्तिककारेण एकं वार्तिकं तत्र उपस्थापितं, यनः प्रतिषिधो वाच्यः। परन्तु भाष्यकारस्तु तादृशं वार्तिकं प्रत्याचक्षाणः एकां युक्तिं तत्र भाष्यकारः प्रस्तौति, यत् कथमिव झलो झलि इत्यतः झलः अपकर्षणेन संयुगान्तस्य झलः एव लोपो भवति इति युक्त्या यनः प्रतिषिधो वाच्यः इति वार्तिकं तेन प्रत्याख्यातम्। इत्येतावता ज्ञातं भवति यत् भाष्यकारस्य पाणिनिन्यासे कियती श्रद्धा वर्तते। अतः यत्र तत्र भगवान् भाष्यकारः सूत्रार्थविवेचनप्रसङ्गे वदति यत् सिद्धत्येवम् एवं न्यासेपि रूपं तु सिद्ध्यति परन्तु अपाणिनीयं भवति, सूत्रं भिद्यते इत्येतावता एतद्वचनेन ज्ञातं भवति यत् भाष्यकारस्य भगवतः पतञ्जलेः पाणिनौ कियती श्रद्धा विद्यते, कथङ्कारं तत्र तद् वाग्विन्यासे सर्वविधायाः भाषायाः समस्यायाः समाधानं। पाणिनिम् आलक्ष्य स्वयमेव भाष्यकारः एकं वचनं ब्रवीति, प्रमाणभूतः आचार्यः
दर्भपवित्रपाणिः शुचावकाशे प्राङ्मुखः उपविश्य महता प्रयत्नेन सूत्राणि प्रणयति स्म. तत्र अशक्यं वर्णेनापि अनर्थकेन भवितुं किं पुनः यथा सूत्रेण. सामर्थ्ययोगात् न हि किञ्चिदत्र पश्यामि शास्त्रे यत् अनर्थकं स्यात् इति वचनात् विज्ञातं भवति यत् महता वैदग्ध्येन, महता तपसा, महता अवधानेन सूत्रकारः प्रतिसूत्रं रचयति. तत्र तस्य अवधानताम् आलक्ष्य ऋषयः तं भगवन्तं पाणिनिं प्रशंसन्ति वारं वारम्. अथापि इदं व्याकरणं वेदाङ्गं विद्यते. वेदाङ्गं यथा अङ्गेषु मानवशरीरस्य यथा मुखस्य प्राधान्यं, तथैव वेदाङ्गेषु व्याकरणस्य प्राधान्यम्. उक्तं भर्तृहरिणा, आसन्नं ब्रह्मणस्तस्य तपसामुत्तमं तपः, प्रथमं छन्दसामङ्गम् आहुर्व्याकरणं बुधः. वस्तुतः पाणिनिव्याकरणं न केवलं वेदाङ्गं, न केवलम् एकं महाशास्त्रम्, अस्य मूलं वेदः. यथा इदं व्याकरणम् अर्थव्युत्पादनद्वारा वेदानाम् अर्थप्रकाशनेन वेदम् उपकरोति. यथा अङ्गानि मानवशरीरं रक्षन्ति, उपकुर्वन्ति, अत्र अङ्गपदेन न तत्र मानवस्य अङ्गमिव अङ्गं वर्तते, अपि तु अङ्गं नाम उपकारकं. तु वेदस्य उपकारकत्वात् न केवलं वेदस्य, अन्येषामपि शास्त्राणाम् उपकारकमिदं शास्त्रं विद्यते. तथैव वेदाङ्गं नाम वेदस्य अतितरां महत्त्वपूर्णम् उपकारकं शास्त्रं व्याकरणम्. यतः व्याकरणज्ञानं विना न कोऽपि वेदज्ञः भवितुमर्हति. अत एव भगवान् पतञ्जलिः आह व्याकरणप्रयोजनकथनावसरे रक्षार्थं वेदानाम् अध्येयं व्याकरणं. यश्च व्याकरणं न जानाति स कथमपि वेदं रक्षितुं नार्हति. यतोहि लोपागमवर्णविकारज्ञो हि सम्यक् वेदान् परिपालयिष्यति. यश्च व्याकरणं जानाति अत्र लोपः, अत्र वर्णविकारः, इत्थं सर्व इत्थं सर्वं स परिचिनोति. अतः यश्च व्याकरणं न जानाति स तत्र तत्र तादृशं प्रयोगं दृष्ट्वा प्रयोगैकशरणाः ये सन्ति, कदाचित् इमे प्रयोगाः प्रामादिकाः इति ते तैः सम्भाव्येरन्. अतो हेतोः प्रामादिकाः मा सम्भाव्येरन् इति हेतोः नूनं वेदज्ञेन वैयाकरणेन भाव्यम्. यश्च वैयाकरणः स लक्षणदर्शित्वा सर्वं जानाति, अत्र एवम् अभूत्, एवम् अभूत्, अतः तस्य भ्रमो न भवति, तत्सम्यक् अर्थं स अध्यवस्यति. अतः व्याकरणज्ञानम् इदं व्याकरणं सुतरां वेदाङ्गं वर्तते. किञ्च तस्य मूलमपि वेदः एव. यथा च ज्ञायते भगवता शङ्करेण महेश्वरेण पाणिनये अक्षरसमाम्नायः प्रदत्तः. अक्षरसमाम्नायः खलु आनुपूर्विकः वेदः एव. अत एव इदं व्याकरणम् आलक्ष्य वेदानां वेदः इति छान्दोग्योपनिषदि वर्तते. तर्हि अयुण् इत्यादि सूत्राणि वेदत्वेन, वेदरूपेण लोके ख्यातानि सन्ति. यद्यपि अत्र विषये वर्तते विदुषां विषम्वादः, ये च प्राचीनवैयाकरणाः सन्ति, काशिककारप्रभृतयः, अन्ये च ते इत्थं स्वीकुर्वन्ति यत् अक्षरसमाम्नायः पाणिनिना रचितः. परन्तु अत्र विषये विदुषां विवादः भवतु नाम, परन्तु नागेशभट्टस्य अत्र भूयान् आग्रहः वर्तते इयम् आनुपूर्विका श्रुतिः. अतः श्रुतिमूलकत्वात् अस्य पाणिनिव्याकरणस्य वेदाङ्गत्वं. यत् पाणिनिव्याकरणे यः क्रमः वर्णितः स क्रमः कः, तद्दृष्ट्या यदि विचारः क्रियते तर्हि इत्थम् अस्माभिः नूनं चिन्तनीयं यत् किमपि व्याकरणम् अभिनवं शब्दं न निर्माति, यतः शब्दाः नित्याः इति वैयाकरणानां सिद्धान्तः. तत्र नित्येषु शब्देषु कथं व्युत्पादनं स्यात्, अतः ये शब्दाः सिद्धाः सन्ति, नित्याः सन्ति, तेषां नित्यानां सिद्धानां प्रथितानां शब्दानाम् अन्वाख्यानम् अस्माभिः क्रियते. अतः तत्र तत्र भाष्ये उच्यते सदैव शास्त्रेण अन्वाख्यायते. ये सन्तः सिद्धाः शब्दाः
तेषामेव व्याकरणशास्त्रेण व्युत्पादनं क्रियते. कथं कश्च अवयवार्थः कश्च समुदितार्थः इत्येवं रूपेण व्युत्पादनं तत्र तत्र प्रदर्श्यते. शब्दसागरः महान् वर्तते, तत्र शब्दसागरात् तेषां समेषां शब्दानां सङ्ग्रहणम् एव महत्कठिनं. तत्रापि प्रतिवाक्यं वाक्येभ्यः तानि तानि पदानि सङ्गृह्य तेषां समुच्चयः, पदानां पुनः पृथक् पृथक् विभागः. पदान्यपि बहुविधानि भवन्ति, रूढशब्दाः भवन्ति, केचन च यौगिकाः भवन्ति, केचन च भिन्नप्रकारेण व्याख्याः भवन्ति. तेषां समेषां पुनः वर्गीकरणं सूत्रकारेण कृतं. वर्गीकृतानां तेषाम् अन्वाख्यानं कथमस्माभिः कर्तव्यम् इत्यपि विचारः कृतः. तत्र विचारे कथं सूत्रकारेण व्याकरणे पदानां व्युत्पादनं कृतम् इत्र अस्माभिः ध्यानम् अवश्यं देयम्. मन्ये त्रयो विभागाः अत्र सम्भवन्ति. वाक्यानां वाक्येभ्यः पदानां सङ्कलनं, पुनः पदेषु प्रकृतिप्रत्यये विभाजनं कथमिव कृतं तद् नूनं द्रष्टव्यम्. तत्र प्रथमे अध्याये अस्माभिः दृश्यते यत् व्याकरणशास्त्रोपयोगिनीनां संज्ञानां परिभाषानां च सङ्ग्रहः सूत्रकारेण कृतः. पुनः द्वितीयाध्यायेपि एवमेव किमपि दृश्यते. तृतीयचतुर्थपञ्चमेषु अध्यायेषु यानि च पदानि सङ्गृहीतानि तेषां सङ्गृहीतानां पदानां व्युत्पादनं कृतं प्रकृतिप्रत्ययविभाजनद्वारा. विभाजनप्रदर्शनक्रमेण तेषां पदानां विभाजनं कृतं. पुनः तृतीयाध्याये धातुतः जायमानानां प्रत्ययानां कथम् अनुशासनं कर्तव्यं, धातुम् उद्दिश्य के के प्रत्ययाः भवन्ति, के के प्रत्ययाः अनुशासनीयाः इति सर्वं तत्र व्यवस्थापनं दीयते. तत्रापि प्रथमं धातुत्वसम्पादकाः प्रत्ययाः उक्ताः, अनन्तरं कृत् प्रत्ययाः उक्ताः. धातोः विधीयमानानां प्रत्ययानां कथनानन्तरं पुनः चतुर्थाध्याये अस्माभिः दृश्यते यत् ज्ञाप्रातिपदिकात् इत्यस्य कृते ञन्तात् आवन्तात् प्रातिपदिकाच्च ये ये प्रत्ययाः भवन्ति तेषां समेषां प्रत्ययानां तत्र यथाक्रमं विवेचनं सूत्रकारेण कृतं. पञ्चमाध्याये किञ्च चतुर्थाध्यायस्य अवसाने तद्यत् प्रत्ययाः अपि तेन वर्णिताः. मन्ये महदिदं प्रकरणं भूयान्तस्य विस्तारो वर्तते तद्यत् प्रत्ययानां. तर्हि तृतीये अध्याये, तृतीयाध्याये, चतुर्थाध्याये, पञ्चमाध्याये च अध्यायत्रये प्रकृतिप्रत्ययविभाजनद्वारा तेषां समेषामेव पदानां व्युत्पादनं सूत्रकारेण कृतं. किञ्च तदनन्तरं षष्ठाध्याये, सप्तमाध्याये च अस्माभिः इदम् अवलोक्यते यत् आगमानाम् आदेशानां पदव्युत्पादनक्रमे आवश्यकानाम् उपकरणानां तेषां व्याकरणे व्याकरणसहायकवस्तूनां तत्र सङ्ग्रहः दृश्यते. अनन्तरम् अष्टमाध्याये यः प्रथमः पादः वर्तते स तु अङ्गाधिकारी यः पादः, तत्र अङ्गसम्बन्धिकार्यं निर्दिश्यते. किञ्च पुनः या त्रिपादी वर्तते सा च त्रिपादी तत्र पूर्वापर्यक्रमेण परिशिष्टरूपा वर्तते, ऐच्छिकी वर्तते. तत्र परस्परं बाध्यबाधकभावनिबन्धनाय बोधाय सम्पूर्णापि त्रिपादी तत्र उपन्यस्ता विद्यते. इत्थम् अस्माभिः यदि विचारः क्रियते सम्यक्तया तर्हि प्रथमद्वितीयाध्याययोः संज्ञानां परिभाषानां च विवेचनं तृतीयचतुर्थपञ्चमेषु अध्यायेषु सङ्गृहीतपदानां प्रकृतिप्रत्ययविभाजनद्वारा व्युत्पादनं दृश्यते. षष्ठसप्तमाध्याययोः अस्माभिः आगमानां किञ्च आदेशानां च व्यवस्थापनं दृश्यते. अष्टमाध्याये प्रथमपादे अङ्गाधिकारीयं कार्यं दृश्यते. किञ्च परिशिष्टा या त्रिपादी वर्तते सा तु ऐच्छिकी वर्तते. तत्र पूर्वत्रासिद्धम् इति सूत्रं यतः आरभ्य सम्पूर्णापि त्रिपादी
आरब्धा वर्तते तत्र ऐच्छिक्यां तस्यां त्रिपाद्याम् अस्माभिः तानि तानि सर्वाण्यपि सूत्राणि दृश्यन्ते यत्र बलाबलविचारः क्रियते एकं प्रति द्वितीयस्य बाध्यता असिद्धता वा इति सर्वेपि अर्थाः तत्र तत्र विचार्यन्ते इत्थम् अस्माभिः अष्टाध्याय्याम् अध्यायभेदेन प्रत्यध्यायं के के विषयाः वर्णिताः इति संक्षेपेण अत्र विवेचिताः एतदनन्तरं भगवतः पाणिनेः शब्दानुशासनविषये या सूक्ष्मीक्षिका वर्तते तस्याः सूक्ष्मीक्षिकायाः विषये कश्चित् दृष्टिपातः क्रियते एतत् सत्यं तपःस्वाध्यायमूलमेव ऋषित्वं भवति ऋषित्वं विना सूक्ष्मदृष्टिः नासाध्यते नूनम् अत्र सूक्ष्मदृष्टिः वर्तते पदानां वाक्यानां वर्गीकरणदृशा वर्गीकृतानां तेषां कथमपि व्युत्पादनं कर्तव्यम् एतत् महत् कठिनं कार्यं तत् कार्यम् अनायासेन सूत्रकारेण कृतं वस्तुतः सूत्रकारेण सूत्रे सर्वमपि शास्त्रजातम् उपन्यस्तम् अत एव केनापि विदुषा उक्तं सूत्रेषु अभिहितं सर्वं यद्वृत्तौ यच्च वार्तिके सूत्रेष्वेव सर्वं विद्यते वस्तुतः वार्तिकानामपि महत्त्वं वर्तते भाष्यस्य तु अतितरां महत्त्वम् अथापि यदि सूत्रकारेण सूत्रे यत् लिखितं तस्य सम्यक् अध्ययनं क्रियते नूनं ज्ञातं भवति यत् सूत्रेषु सर्वमपि रहस्यजातम् उपनिबद्धं वर्तते एतदनन्तरम् एतत् अनन्तरम् अस्माभिः इदं चिन्तनीयं यत् लाघवमूलिकादृष्टिः सूत्रकारस्य वर्तते अत एव प्रथमं प्रत्याहारशरण्याः आश्रयणं विद्यते प्रत्याह्रियन्ते संक्षिप्यन्ते वर्णाः यत्र इति प्रत्याहारः इति व्युत्पत्तिः विद्वत्सु प्रसिद्धा एव अक् अच् हल् इत्येवं विधाः ये प्रत्ययाः पाणिनिव्याकरणे दृश्यन्ते प्रत्याहारस्य आश्रयणम् एतत् आश्रयणेन विज्ञातं भवति यत् पाणिनेः या दृष्टिः वर्तते सा दृष्टिः लाघवमूलिका वर्तते यदि इत्थं न स्यात् तर्हि अस्य विधेः तेन आश्रयणं न कृतं स्यात् किञ्च अनुवृत्तेः यः क्रमः सूत्रकारेण स्वीकृतः अयमपि क्रमः सूत्रकारस्य लाघवमूलिकां दृष्टिं पुष्णाति एकत्र सूत्रम् उपन्यस्तं तस्य सूत्रस्य पुनः सूत्रान्तरेषु अनुवृत्तिः भवति तेन प्रतिसूत्रं तेषां वाक्यानाम् आवृत्तिः न क्रियते अतः आवृत्त्यभावेन यल्लाघवम् आसादितं तल्लाघवं सूत्रकारस्य महद्वैशिष्ट्यम् अभिव्यनक्ति इत्थमेव सूत्रकारेण तत्र तत्र व्युत्पादनक्रमे शब्दानुशासनक्रमे गणः भावोऽपि स्वीकृतः यथा विविधाः गणाः कल्पिताः यस्मिन् गणे बहुविधाः शब्दाः सङ्गृहीताः गणद्वारा अनुशासनेन नूनं लाघवं भवति शब्दानां व्याकरणे व्युत्पादने एवमेव निपातनानामपि व्यवस्थापनं सूत्रकारेण कृतं यथा किमपि कश्चित् शब्दः किमपि पदं सामान्येन लक्षणेन न सिध्यति तदानीं बहूनि कार्याणि तत्सिद्धौ यदि विधातव्यानि भवन्ति तदर्थं सूत्रकारः निपातनं प्रयुङ्क्ते तद्यथा राजन्वान् स्वराज्ये छन्दसि छन्दसि निष्ठर्कदेवः यः प्रणयोच्छिस्य इत्यादि यत् सूत्रजातं वर्तते तत्र अस्माभिः अवलोक्यते यत् निपातनानि तत्र तत्र सूत्रकारेण कृतानि निपातनानाम् आश्रयणेनापि सूत्रकारस्य सूक्ष्मदर्शिता प्रमाणिता भवति यदि सामान्यसूत्रेण तेषां पदानां व्युत्पादनं क्रियेत तर्हि एकस्य रूपस्य सिद्ध्यै बहूनि सूत्राणि तत्र उपयुक्तानि स्युः तन्मा भूत् अतो हेतोः अस्याः अपि निपातनविप्रणाल्याः आश्रयणं सूत्रकारेण कृतम् इत्थमेव अन्योपि विधिः आश्रियते सूत्रकारेण तत्र तत्र लाघवसम्पादनाय यथा छान्दसानां रूपाणां सिद्ध्यै छन्दसि बहुलं छन्दसि बहुलं बहुलद्वारा सूत्रकारेण बहुलशब्दप्रयोगेन भूयसाम् अर्थानां बहूनां विधीनाम् एकत्रैव समावेशः क्रियते तद्यथा एकं सूत्रं विद्यते उदाहरणाय अस्माभिः गृहीतुं शक्यते विशेषणं विशेष्येन बहुलम् एतेन सूत्रेण विशेषणं यत् पदं तस्य पदस्य
विशेष्यवाचकपदेन समासो भवति। यथा उदाहरणं भवति नीलोत्पलं, नीलं यत् उत्पलं तत् नीलोत्पलम्। अत्र बहुलग्रहणं वर्तते सूत्रे, बहुलग्रहणसामर्थ्यात् क्वचित् समासो जायते, क्वचिच्च समासो न भवति, क्वचिच्च नित्यसमासः। तद्यथा कृष्णसर्पः, कृष्णसर्पः अत्र नित्यसमासो भवति। एवमेव एकत्र समासः न जायते, यथा रामुजामदग्न्यः, इत्यत्र बहुलग्रहणसामर्थ्यात् समासो न भवति। क्वचिच्च नित्यसमासः, क्वचिच्च समासाभावः, क्वचिच्च विकल्पेन समासः, एतत् सर्वं बहुलग्रहणसामर्थ्यात् भवति। बहुलग्रहणेनापि सूत्रकारेण लाघवम् अनुष्ठितं शब्दानुशासनविधौ। किञ्च अन्येपि बहुविधाः विधयः तत्र तत्र लाघवानुरोधात् सूत्रकारेण सुकृताः। अस्माभिः इत्थमुच्यते यत् लोके बोधस्तु वाक्यादेव भवति, निराकाङ्क्षबोधस्य जनकं वाक्यं भवति, परन्तु तेषां समेषां वाक्यानां वक्तृभेदात्, देशभेदात्, कालभेदात् आनन्त्यं वाक्यानां विद्यते। अतः समेषां वाक्यानां सङ्केतग्रहः असम्भवः। सङ्केतग्रहभावे कथम् अनुशासनं? अतः तेषु तेषु वाक्येषु पदानि कल्पितानि, तत्र तेषां कल्पितानां पदानां पुनः प्रकृतिप्रत्ययविभागः कल्पितः। इयं प्रकृतिः, अयञ्च प्रत्ययः, अयञ्च प्रकृत्यर्थः, अयञ्च प्रत्ययार्थः, अयञ्च समुदितार्थः। इत्थं वस्तुतः इयं काल्पनिकी एव, असत्या, नितान्तम् असत्या। अथापि असत्येन कल्पनेन सत्यस्य वाक्यार्थस्य शब्दस्य शब्दार्थस्य बोधो जायते। अतः कदाचित् असत्यमाध्यमेनापि सत्यस्य अर्थस्य प्राप्तिः भवति रेखागवेन्यायेन। अत उक्तं भर्तृहरिणा, असत्ये वर्तमनि स्थित्वा ततः सत्यं समीहते। असत्येनापि वर्तमना सत्यस्य वस्तुनः प्राप्तिर्भवति। अतः सूत्रकारेण यः व्युत्पादनक्रमः आश्रितः तत्र वस्तुतः काल्पनिकता वर्तते, तथापि तस्यां कल्पनायां सत्यां जायमानः अर्थः अस्तु नित्य एव। सूत्रकारेण एका अन्यापि कल्पना दृश्यते, सा नितान्तं बुद्धिमत्तया तत्र आसञ्जिता कल्पना, तत्र निबद्धा कल्पना वर्तते। अनुबन्धानां या सृष्टिः वर्तते प्रकृतिभागे, प्रत्ययभागे, आगमभागे, आदेशभागे, ये अनुबन्धाः तत्र निबद्धाः, तेषाम् अनुबन्धानाम् अनुशासनेन बहूनां कार्याणां सिद्धिः भवतीति विचारे सूत्रकारेण ते अनुबन्धाः कल्पिताः। तद्यथा यत्र णकारस्य इत्संज्ञां कृत्वा क्वचित् विधेये णकारं तत्र संयुनुक्ति सूत्रकारः, तत्र णकारयोगेन वृद्ध्यादिकं कार्यम् आलक्ष्य इदम् अनेन वृद्ध्यादिकं कार्यं भविष्यति इति मनसा विचिन्त्य तेन णकारस्य इत्त्वं करोति। एवमेव कित्त्वं, णित्त्वम्, एतत् सर्वं बहुधा विमृश्य कार्यान्तरं च आलक्ष्य एतेन कृतेन बहुविधं कार्यं सम्पादयिष्ये सम्पादितं स्यात् इति सर्वं मनसा विभाव्य तेन तत्र तत्र अनुबन्धाः तत्र तत्र विधेषु संयोजिताः। एवमेव अनुबन्धानाम् आसञ्जने वैदिकस्वराः अपि पुरोजनतया अस्माभिः उन्नेतुं शक्यन्ते। यत्र लितिस्वरः लकारस्य इति भवति, चित्स्वरः, किञ्च कित्स्वरः, पित्स्वरः, कितः इति सूत्रं, लिति इति सूत्रं, चितः इति सूत्रं, बहुभिः सूत्रैः अनुबन्धमूलकाः ये वैदिकस्वराः सन्ति ते अनुशिष्टाः सन्ति। इत्थमेव अनुबन्धानां कल्पने अस्माभिः पाणिनेः काचित् दृष्टिविशेषः अस्माभिः आलक्ष्यते। तद्यथा अस्माभिः एकम् उदाहरणाय ग्रहीतुं शक्यते, यथा तव्यत्तव्यानियरः एकं सूत्रं विद्यते, प्रथितं सूत्रं। तव्य तव्यत् इति प्रत्ययद्वयं वर्तते, अन्यतरेनापि प्रत्ययेन कृतेन रूपं भवितव्यं, गन्तव्यम् इत्यादि सिद्ध्यति, अथापि प्रत्ययद्वयस्य कल्पना विद्यते। तत्र अनुबन्धमूलकं यद् वैलक्षण्यं, स्वरनिबन्धनं वैलक्षण्यं भवतु, अन्यद्वा वैलक्षण्यं भवतु, तत्र आसादयितुं, तत्र प्रकाशयितुं सूत्रकारेण प्रत्ययद्वयम् अत्र कल्पितम्। इत्थम् अष्टाध्याय्याः ख्यानक्रमे बहुविधाः वृत्तयः सन्ति। महाभाष्यं तु
पतञ्जलेः प्रथत एव किञ्च वार्तिकम् अनन्तरं प्रवृत्तं भाष्यं प्रवृत्तम् अतः पुरुषोत्तमदेवस्य भाषावृत्तिः काशिकावृत्तिः प्रथते वार्तिकानि लोके दृश्यन्ते भाष्यं तु अतितरां महत्त्वपूर्णं विद्यते एव अनन्तरं पाणिनिव्याकरणस्य अध्ययनाध्यापनपरम्परायां शाखाद्वयं विभक्तं नव्यव्याकरणपरम्परायाः प्राचीनव्याकरणपरम्परायाश्च अत्र भेदः दृश्यते तत्र सूत्राणि तान्येव वार्तिकान्यपि तान्येव महाभाष्यञ्च तदेव परन्तु काशिकाकारं यावत् यद्व्याख्यानम् अभूत् तत्र व्याख्याने तद्व्याख्यानं क्वचित् क्वचित् भाष्यविरुद्धम् अदृश्यत तादृशस्य व्याख्यानस्य परिष्काराय किञ्च वैयाकरणान्तरैः व्याकरणं यद्दुष्टं तस्य परिष्काराय भट्टोजिदीक्षितः वैयाकरणसिद्धान्तकौमुदीनामकं ग्रन्थं व्यरीरचत् तेन ग्रन्थेन यः चिन्तनस्य क्रमः समारब्धः तस्य क्रमस्य नव्यव्याकरणपरम्परायाम् अतितरां महत्त्वं विद्यते अतः दीक्षितात् आरभ्य व्याकरणचिन्तनपरम्परायाः यः क्रमः आरब्धः स च क्रमः नव्यव्याकरणपरम्परायाः क्रमः ततः प्राक् या शरणिः या च पद्धतिः आसीत् व्याकरणसूत्राणां भाष्याणां च चिन्तनस्य स च क्रमः सा च पद्धतिः प्राचीना पद्धतिः वस्तुतः लक्ष्यं तदेव साधनानि च तान्येव परन्तु दीक्षितस्य लक्ष्योन्मुखं व्याख्यानं किञ्च अन्येषाम् आचार्याणाम् अष्टाध्यायीसूत्राणां क्रमानुरोधेन व्याख्यानं वस्तुतः नव्यवैयाकरणैरपि स क्रमः आद्रियते अन्यथा कथं वाद्यवादकभावादीनां विचारः सूत्राणां पौर्वापर्यविचारो वा भवेत् तथापि व्याकरणे स एव क्रमः नव्यपरम्परायाः क्रमः यत्र चिन्तनानां प्रासस्त्यं सूक्ष्मत्वं वर्तते चिन्तने तत् नव्यव्याकरणे दृश्यते पाणिनिव्याकरणस्य स्वाध्यायक्रमः यः दृश्यते स च क्रमः त्रिधा अस्माभिः विभाजयितुं शक्यते त्रिधा तस्य निरूपणं कर्तुं शक्यते एकः क्रमः न्यासक्रमः सूत्रे इदं पदं व्यर्थम् इदं च आवश्यकं प्रतिपदप्रयोजनमूलकं यद्व्याख्यानं तद्व्याख्यानं भवति न्यासक्रमस्य व्याख्यानं किञ्च पुनः किन्नाम आदित्वं किन्नाम अन्त्यत्वं किन्नाम प्रातिपदिकत्वं किन्नाम प्रातिपदिकार्थत्वम् इति रीत्या लक्षणस्य परिष्कारक्रमेण यत् सूक्ष्मत्वं चिन्तने समागतं यच्च नव्यन्यायशरण्या पदार्थानां स्वरूपं पदार्थानां तत्त्वावधारणं यत् मनीषिभिः कृतं स च क्रमः परिष्कारक्रमः वर्तते यच्च व्याकरणस्य दार्शनिकः क्रमः यथा व्याकरणं वेदाङ्गं वर्तते शास्त्रं वर्तते अतः नूनम् अनेन शास्त्रेण मोक्षसाधकेन भाव्यम् अतः मोक्षोपकारकतया व्याकरणगतप्रमेयानां विचारः यदा दर्शनशास्त्रप्रथितपद्धत्या आरब्धः तदानीं व्याकरणस्य दार्शनिकोऽपि पक्षः समारब्धः यस्य उपक्रमः आगमे दृश्यते यस्य उपक्रमः भाष्ये दृश्यते यस्य च उपक्रमः भर्तृहरेः वाक्यपदीये दृश्यते तान् सर्वान् ग्रन्थान् आलोच्य व्याकरणस्य दार्शनिकं स्वरूपं तत् अस्माकं समीक्षां पुरस्तात् विद्यते आगतं विद्यते पाणिनिव्याकरणस्य भूयान् संस्कारः यावत् तस्य नास्ति तावत् संस्कृतस्य संस्कृतत्वम् अक्षुण्णं तेन कर्तुं न पार्येत अतः इदं शास्त्रं सर्वैरपि अभ्यसनीयं पाणिनीयसूत्राणाम् अभ्यासः कर्तव्यः सूत्रगतानाम् अर्थानां चिन्तनं कर्तव्यं कथङ्कारं सूत्रकारेण भाषायाः परिष्कारः कृतः भाषायाः व्यवस्थापनं कृतं भाषायाः संस्कारः भाषायाः व्युत्पादनं कृतं तत्सर्वम् अधिगन्तुं पाणिनिव्याकरणे प्रयासः करणीयः सर्वैरपि इत्युक्त्वा अहं विरमामि।